જય શ્રી સ્વામિનારાયણ. આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ. આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ. તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાય શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી. હરિ ઓમ સહસ્ર શીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વત્ર સ્પૃતપાત્યતિષ્ઠદશાંગુલમ પુરુષ એવેતકૌ સર્વં જદભૂतं જશ્ચ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમા તો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃતં દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાડ મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિં સાત તથોદ્ધવમ તર્તો વીતાસુરેભ્યોऽહં સદ્ધર્માં સ્થાપયન્ન જ સદ્ધર્માં સ્થાપયન્ન જ. બોલો સ્વામિનારાયણ ભગવાનની જય. શ્રી હરિ કૃષ્ણ મહારાજની જય. શ્રી રાધારમણ દેવની જય. શ્રી લક્ષ્મી નારાયણ દેવની જય. શ્રી નરનારાયણ દેવની જય. શ્રી ગોપીનાથજી મહારાજની જય. શ્રી મદન મોહનજી મહારાજની જય. શ્રી કષ્ટભંજન દેવની જય. અથ દ્વિતીય પ્રકરણે ષટ્ચત્વારિંશોऽધ્યાયः. શ્રીનારાયણમુનિરુવાચ સ્વામિનારાયણાય સ્વાહા. यूयं हि मद्यपालोके धूर्तः स्थपतिताद्धमः अप्रमाणम सत्शास्त्रं युष्माकं मुख्यमस्ति यत् स्वामिनारायणाय स्वाहा. केनचिद् मद्यपेनैव पापग्रन्थे घृते हि वः सच्छास्त्रस्य भ्रमोऽस्त्येव ततो भ्रष्टा बभूव हि स्वामिनारायणाय स्वाहा. ब्रह्मज्ञानं सुरापानात् भवेत् तर्हि कुतः श्रमः पूर्वमहद्भिर्मुनिभिस्तपसः क्रियते वृथा स्वामिनारायणाय स्वाहा. मद्यपानां कुलान्येव श्वपचादीनि सन्ति च
प्राप्नुवन्ति कथं नैव मुक्तिं तानि फलप्रियाः स्वामिनारायणाय स्वाहा भ्रामिताः केन यूयं वे कथं प्राप्तस्तदूर्धियम् एकवर्णं जगत् कर्तुं किं वा सृष्टः स्वयंभुवा स्वामिनारायणाय स्वाहा आर्षग्रन्थस्थितान् श्लोकान् मद्यपाननिषेधकान् सप्रमाणात्मसिद्धान्तख्यात्यै दूषयथ ध्रुवं स्वामिनारायणाय स्वाहा गौडी माध्वी च पेष्टी च विज्ञेया त्रिविधासुरा यथेवेका तथा सर्वान् पातव्यादिजोत्तमे हि स्वामिनारायणाय स्वाहा स्वायंभुवो मुनिरिति सुरापानं निषेधति वचनं याज्ञवल्क्यस्य श्रूयतां च तदर्थकं स्वामिनारायणाय स्वाहा अज्ञानात्तु सुरां पीत्वा रेतो विमुत्रमेव च पुनः संस्कारन्मर्हन्ति त्रयो वर्णा द्विजातयः स्वामिनारायणाय स्वाहा पानसं द्राक्षमाधूकं खार्जूरं तालमेक्षवं मधुत्थं सैरमारिष्टं मेरेयं नारिकेरजं स्वामिनारायणाय स्वाहा समानानि विजानीयान् मद्यानेकादशेव तु द्वादशं तु सुरामद्यं सर्वेषामधं स्मृतं स्वामिनारायणाय स्वाहा एवं पुलस्त्योऽपि मुनिर्मद्यपानं निषेधति तत्राधमपदे पाठो युष्माभिः कृत उत्तमः स्वामिनारायणाय स्वाहा ऊर्ध्वाम्ना यः प्रमाणं चेद्भवतां तर्हि मद्यपः श्रुतिः प्रमाणयथ किं क्षोद्रार्था मद्य आत्मनः स्वामिनारायणाय स्वाहा असदेव ततः शास्त्रं योष्माकं धूर्तकल्पितं सर्वशास्त्रविरुद्धत्वात् अप्रमाणं मतं हि वः स्वामिनारायणाय स्वाहा अस्तु वर्णान्तरकथा भवद्भिर्ब्राह्मणैः कथं निशङ्कः पीयते मद्यं वेश्दशास्त्रविगर्हितं स्वामिनारायणाय स्वाहा श्वपच्यादिमुखोच्छिष्टं पीत्वा च पतिताधमाः दूषयध्वे कुतो यूयं ब्रह्मसूत्रेण विप्रतां स्वामिनारायणाय स्वाहा ब्रूतयूयं च विप्रस्य सूरापानविधायकम् एकमेवापि वचनं मार्षग्रन्थे भवेद्यब्धि स्वामिनारायणाय स्वाहा अहं त्वेतन्निषेधस्य वाक्यान् यद्य सहस्रशः ब्रूयामार्षाणि सर्वाणि सप्रमाणानि मद्यपाः स्वामिनारायणाय स्वाहा यक्षरक्षः पिशाचान्नं मद्यं मासं सुरासवं तद्ब्राह्मणेन नातव्यं देवानामश्नता हविः स्वामिनारायणाय स्वाहा इत्यादीनि बहून्येव स्मृतिवाक्यानि सन्ति वै गणितं च सुरापानं महापातकपञ्चके स्वामिनारायणाय स्वाहा सुराम्बुधृत गौमूत्र पयसामग्निसन्निभं सुरापानोऽन्यतमं पीत्वा मरणात् शुद्धिमुत्सृति स्वामिनारायणाय स्वाहा अज्ञानात् प्राश्य विण्मूत्रं सूरा संसृष्टमेव च पुनः संस्कारमर्हन्ति त्रयो वर्णाद्विजातयः स्वामिनारायणाय स्वाहा सुरां पीत्वा द्विजो मोहाद् अग्निवर्णां सुरा पिबेत् इत्याद्यज्ञानपानेऽपि स्मर्यते तस्य निष्कृतं स्वामिनारायणाय स्वाहा पुनः पुनः प्रपिबतां युष्माकं बुद्धिपूर्वकं भविष्यति गतिः का वा जनान् पातयता मदः स्वामिनारायणाय स्वाहा अगम्याः परयोषा हि तत्सङ्गं ये तु कुर्वते तेषां च वेदनां तीव्रां वच्मि भागवतोदितां स्वामिनारायणाय स्वाहा यस्विह वा अगम्यां स्त्रियमागम्यं वा पुरुषं योषिदभिगच्छति तावमूत्रकाशया ताडयन्तस्तिग्मया सूर्म्यालोहमया पुरुषम् आलिङ्गयन्ति स्त्रियं च पुरुषरूपया सूर्म्या स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा इति वाचं भगवता प्रोक्ता माश्रुत्य ते द्विजः अशक्त्याह्युतरं दातुं तूष्णीमासन् भ्रमद्यः स्वामिनारायणाय स्वाहा हरिवाग्भिन्नमर्मार्थ गुरुस्तेषां वृषाज्वलन् तमुवाच महाकालीं पानपात्रकरां स्मरं स्वामिनारायणाय स्वाहा कीचक उवाच स्वामिनारायणाय स्वाहा अस्मन्मन्तेऽपि दोषोऽस्ति सूरापाने वृथा कृते
देवप्रसादमद्यादेः प्राशने कास्ति दूषणं स्वामिनारायणाय स्वाहा यज्ञेषु ब्राह्मणैर्मद्यं मांसं देवनिवेदितं यथेष्टं भक्षमित्याह वेदस्तत्रास्ति किं नवघं स्वामिनारायणाय स्वाहा या वेदविहिता हिंसा न सा हिंसेति कथ्यते रहस्यमित्याज्ञात्वा दूषयस्यत्र न कथनं स्वामिनारायणाय स्वाहा भारते च पुराणेषु बहवो ब्राह्मणा अपि मद्यपामांसभक्षाश्च श्रूयन्ते श्रेष्ठयोषितः स्वामिनारायणाय स्वाहा मार्कण्डेय पुराणे च सप्तशन्त्यां प्रशंसनं यथावन्मद्यमासादेः कृतमस्ति न वेत्सि तत् स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा अप्रमाणं निजं ग्रन्थं ज्ञात्वा त्यक्त्वाथ वैदिकं छलेनाश्रित्य मार्गं तं ब्रुवन्तं हरिरुचिवान् स्वामिनारायणाय स्वाहा श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा देवा हि सात्विकः प्रोक्ता राजसादेत्य दानवाः तामसा राक्षसाद्याश्च पुराणेष्वागमनेषु च स्वामिनारायणाय स्वाहा पयस्सर्पिष्टामृताख्यम् अन्नं देवप्रियं मतं दैत्यानां राक्षसादीनां सुरामांसाशनं प्रियं स्वामिनारायणाय स्वाहा आदिराजेन पृथुना प्रेरिता अत एव हि स्वस्वान्नं दुदुः सर्वे पृथ्वीं धेनुरूपिणीं स्वामिनारायणाय स्वाहा कृत्वा वत्सं सुरगणा इन्द्रं सोमम् अदूदुहन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः स्वामिनारायणाय स्वाहा दैतेया दानवा वत्सं प्रह्लादिमसुरर्षभं विधाया दुदुहन् क्षीरमयः पात्रे सुरासवं स्वामिनारायणाय स्वाहा यक्षरक्षांसि भूतानि पिशाचाः पिशिताशनाः भूतेशवत्सा दुदुः कपाले क्षतजावसवं स्वामिनारायणाय स्वाहा इत्थं श्रीमद्भागवते पुराणे प्रतिपादितं नैवेद्यार्हं न देवानां मद्यं मासं ततो मतं स्वामिनारायणाय स्वाहा राजसानां तामसानां मद्यमांसाशने रुचिः स्वाभाविकी वर्तते तो विध्यपेक्षा न वर्तते स्वामिनारायणाय स्वाहा यज्ञ एव ततो हिंसां नित्यहिंसा निवृत्तये वेदो ब्रूते नत्वभीष्टा हिंसां वेदस्य कर्हिचित् स्वामिनारायणाय स्वाहा भारते च पुराणेषु प्रोक्तमादौ प्ररोचनम् अहिंसा परमो धर्म इत्येव स्थापितं ततः स्वामिनारायणाय स्वाहा मार्कण्डेय पुराणेऽपि सप्तशत्यां चतुःपिब मद्यमांसाशनं कार्यं द्विजेनेति क्व विद्यते स्वामिनारायणाय स्वाहा देव्यः पूजा सुरामांसैर्रहस्ये भवतीति चेत् मार्कण्डेयपुराणे तद्रहस्यं नैव विद्यते स्वामिनारायणाय स्वाहा सुरामांसादिपूजेयं विप्रवर्ज्यामयोदिता इत्यर्थेन निषेधोऽस्ति रहस्येऽपि द्विजन्मनः स्वामिनारायणाय स्वाहा अज्ञात्वा शास्त्रतात्पर्यं त्वादृशाः पापकर्मिणः शिष्यैः सह व्रजन्त्यन्ते महतो निरयान् खलु स्वामिनारायणाय स्वाहा सुरापानं महापापं द्विजानामिति भार्गवः ऊषणः स्थापयामास मर्यादां त्वद्वचः शृणु स्वामिनारायणाय स्वाहा यो ब्राह्मणोऽद्य प्रभृतिः कश्चिन् मोहात् सुरां पास्यति मन्दबुद्धिः अपेतधर्मो ब्रह्मः चैव स स्यात् अस्मिन् लोके गर्हितः स्यात् परे च स्वामिनारायणाय स्वाहा इति शुक्रकृता लोके मर्यादा विद्यते किल महापापं कथं न स्यात् मूलङ्घ्यस्ततस्तव स्वामिनारायणाय स्वाहा गोचर्यामपि नारीषु मनुष्याणां पुरा मुनिः औद्दालकिः श्वेतकेतुर्निशिषेध च तच्छृणु स्वामिनारायणाय स्वाहा विचरन्त्याः पतिं नार्या अद्य प्रभृतिपातकं भ्रूणहत्या समं घोरं भविष्यत्य सुखावहं स्वामिनारायणाय स्वाहा भार्यां तथा व्युच्चरतः कौमारः ब्रह्मचारिणीं पतिव्रतामेतदेव भविता पातकं भुवि स्वामिनारायणाय स्वाहा मासं तु सर्वथा नैव कस्यचिज्जन्तुनोऽपि वे भक्षणार्हं मनुष्याणाम् इति घण्टापथः किल स्वामिनारायणाय स्वाहा यज्ञशेषस्य मांसस्य भक्षणेऽपि द्विजन्मनः
महान् दोषोऽस्ति निर्दोषं मांसं नास्त्येव कर्हिचित् स्वामिनारायणाय स्वाहा यज्ञशेषादिमांसस्य भक्षणे ह्यत एव हि निषेधो भारतेऽस्तीति तद्वाक्यमपि ते ब्रूते स्वामिनारायणाय स्वाहा यजुषा संस्कृतं मांसं निवृत्तो मांसभक्षणात् न भक्षयेद्वृथा मांसं पृष्ठमांसं च वर्जयेत् स्वामिनारायणाय स्वाहा एकतः सर्वमांसानि मत्स्यमांसानि चैकतः भवन्ति पापरूपाणि न विप्रस्तानि भक्षयेत् स्वामिनारायणाय स्वाहा अयमेव हि सिद्धान्तो वेदशास्त्रप्रमापितः असदेव मतं तस्मात् तव मांसाशिनोऽखिलं स्वामिनारायणाय स्वाहा प्राणिमात्रवदमन्तरा क्वचित् प्राप्यते न पललं फलप्रियः जीवघात इह बुद्धिपूर्वकं स्वस्ति दोष इति वो मतं न सत् स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गिजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे जयतल्पपुरे शूद्रशाक्तमतखण्डने मकारपञ्चकोच्छेदन नाम षट्चत्वारिंशोऽध्यायः स्वामिनारायणाय स्वाहा अथ द्वितीये प्रकरणे सप्तचत्वारिंशोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा वाचं निजमतोच्छेत्रीं श्रुत्वेता सह हरे नृप सर्पो यथा मन्त्ररुद्धर्वीर्योऽन्तव्याकुलो ब्रवीत् स्वामिनारायणाय स्वाहा कीचक उवाच स्वामिनारायणाय स्वाहा यदि वेदस्य तात्पर्यं हिंसादौ नैव विद्यते हिंस्रयज्ञः कथं तर्हि कृता देवर्षिभूमिपैः स्वामिनारायणाय स्वाहा वेदशास्त्रपुराणानि तेरिधीतानि किं न वा त्वमेव पण्डितोऽस्येकः सर्वेभ्यो दूषणप्रदः स्वामिनारायणाय स्वाहा अन्नं चराणामचरा ह्यपदः पादचारिणाम् अहस्तहस्तयुक्तानां द्विपदां च चतुष्पदः स्वामिनारायणाय स्वाहा इति भागवत श्लोकः प्रमाणं मासभक्षणे परम्परागतश्चास्ति शिष्टाचारोऽपि हीदृशः स्वामिनारायणाय स्वाहा उष्णश्वेतकेतुभ्यां मर्यादाया प्रवर्तिता सात्विदानीन्तनी ज्ञेया नत्वनादिमतं हि तत् स्वामिनारायणाय स्वाहा मतमाधुनिकं सुज्ञानेव गृह्णन्ति पण्डितः ते तु प्राचीनमध्वान्नं श्रयन्ते सूक्ष्मदर्शिनः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा सत्पण्डिताय मानस्य तस्येत्थं वाचमीश्वरः स आश्रित्य मतं तस्य मर्दयन्नः सद्वचः स्वामिनारायणाय स्वाहा श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा हिंस्रकर्मपरान्नाहं दूषये किन्तु वैदिकः एवमेवास्ति सिद्धान्तः स एव कथितो मया स्वामिनारायणाय स्वाहा भारते मोक्षधर्मेषु भीष्मो राजा युधिष्ठिरं निःसंशयं तमेवाह तद्वचांसि निशामय स्वामिनारायणाय स्वाहा अव्यवस्थितमर्यादेर्विमूढैर्नास्तिकैर्नरेः संशयात्मभिर्व्यक्तेर्हिंसां समनुवर्णितः स्वामिनारायणाय स्वाहा सर्वकर्मसहिंसा हि धर्मात्मा मनुरब्रवीत् कामकाराद्विहिंसन्ति बहिर्वेद्यां पशून्नराः स्वामिनारायणाय स्वाहा तस्मात् प्रमाणतः कार्यो धर्मः सूक्ष्मो विजानता अहिंसा सर्वभूतेभ्यो धर्मेभ्यो जायसी मता स्वामिनारायणाय स्वाहा यदि यज्ञांश्च वृक्षांश्च यूपांश्चोद्दिश्य मानवाः पृथ्थमांसानि खादन्ति नैष धर्मः प्रशस्यते स्वामिनारायणाय स्वाहा सुरं मत्स्यान् मधुमासान् मासवं कृशरोदनं धृतेः प्रवर्तितं ह्येत् नैतद्वेदे तु कल्पितं स्वामिनारायणाय स्वाहा मानान् मोहाच्च लोभाच्च लोल्यमेतत् प्रकल्पितं विष्णुमेवाभिजानन्ति सर्वयज्ञेषु ब्राह्मणाः स्वामिनारायणाय स्वाहा पायसेः सुमनोभिश्च तस्यापि यजनं स्मृतं यज्ञियाश्चैव ये वृक्षा वेदेषु परिकल्पितः स्वामिनारायणाय स्वाहा यच्चापि किञ्चित् कार्तिक्यम् अन्नं चोक्षैः सुसंस्कृतं महत्सत्त्वैः शुद्धभावैः सर्वं देहार्वमेव तत् स्वामिनारायणाय स्वाहा इति भारतवाक्यानि कथितानि चतुः पिब श्रीमद्भागवतस्यापि सिद्धान्तो सत्यमेव हि स्वामिनारायणाय स्वाहा आहुर्धूम्रधियो वेदं सकर्मकमतद्विदः अग्निमुग्धा धूमतान्ताः स्वं लोकं न विदन्ति ते स्वामिनारायणाय स्वाहा कामिनः कृपणा लुब्धा पुष्पेषु
फलबुद्धयः पशून् द्रुह्यन्ति विस्त्रब्धाः प्रेत्य खादन्ति ते च तान् स्वामिनारायणाय स्वाहा न दद्यादामिषं श्राद्धे न चाद्याधर्मतत्त्ववित् मुन्यन्न हि स्यात् परा प्रीतिर्यथा न पशुहिंसया स्वामिनारायणाय स्वाहा वाक्येरित्यादिभिः साक्षात् पशुघातो मकेष्वपि निषिद्धः श्रीभागवते किं पुनस्त्वन्यथा वद स्वामिनारायणाय स्वाहा सप्तर्षयो बालखिल्यास्तथैवोचूर्मरीचिपाः अमांसभक्षणं सर्वे प्रशंसन्ति महर्षयः स्वामिनारायणाय स्वाहा स्वमासं परमासेन यो वर्धयितुमिच्छति स सिदत्येव नियतम् इत्युवाच च नारदः स्वामिनारायणाय स्वाहा न भक्षयति यो मांसं न हन्यान्न च घातयेत् स पूज्यः सर्वभूतानाम् इत्याहाद्यो मनुर्वचः स्वामिनारायणाय स्वाहा मधुमासः निवृतो यः स दाता स च यज्ञकृत् स तपस्वी च विज्ञेय इति प्राह बृहस्पतिः स्वामिनारायणाय स्वाहा मासि मास्यश्वमेधेन यो यजेत शतं समाः सोमांसाशी च तुल्योस्तो भीष्म इत्याह धर्मजं स्वामिनारायणाय स्वाहा आदावज्ञानतो भुक्त्वा मांसं पश्चात्निवर्तते सोऽपि तत्फलमाप्नोति पुनः खादन्ति चेन्न तत् स्वामिनारायणाय स्वाहा यो विद्वान् सर्वभूतेभ्यो भवेत् अभयदः सदा स प्राणदो भवेन्नूनं विश्वास्यो दृश्य एव च स्वामिनारायणाय स्वाहा प्राणा यथात्मनोऽभीष्टास्तथा ज्ञेयः परस्य च नास्ति मृत्युसमं दुःखं सर्वेषामपि देहिनां स्वामिनारायणाय स्वाहा ब्रह्मस्वरूपनिष्ठानां मुनीनां त्यागिनामपि प्राप्ते स्ववधकाले तु जायते न प्रसन्नता स्वामिनारायणाय स्वाहा अत एव वधे तेषां ब्रह्महत्याधिकं स्मृतः धर्मशास्त्रे महान् दोषो विदेहानामपि ध्रुवं स्वामिनारायणाय स्वाहा तथा मराणां सर्वेषां यज्ञभागभुजमपि वधकाले क्वचित् प्राप्ते महतीर्भिर्हि जायते स्वामिनारायणाय स्वाहा जीवहिंसा पापमेव देवास्ते तर्हि जानते पलायमानः प्रसञ्छन्नं वसन्तः कंदरादिषु स्वामिनारायणाय स्वाहा तथा हिंसा नरा ये च तेऽप्यत्र स्ववधक्षणे प्राप्ते त्रस्यन्ति नितरां प्रद्रवन्त इतस्ततः स्वामिनारायणाय स्वाहा अतिक्रूरा अपि च ते तदानीं यान्ति रङ्गताम् अहिंसां च प्रशंसन्ति निन्दन्तो अहिंसनं मुहुः स्वामिनारायणाय स्वाहा भावि स्वमृत्युवार्तायाः श्रवणेऽपि महद्भयं जायते हृदये पुंसां कम्पश्च विदुषामपि स्वामिनारायणाय स्वाहा तदा तु हन्यमानानां पापेर्मांसार्थिभिर्बलात् जीवानां रोगहीनानां कथं न स्याद्वयं महत् स्वामिनारायणाय स्वाहा ईदृक्कर्म कृतां पुंसां क्रूराणां निर्दयात्मनां कुतः सौख्यं भवेदत्र परलोके च पापिनां स्वामिनारायणाय स्वाहा न हि मासं तृणकाष्ठात् उपलाब्ध्वापि जायते हननादेव जन्तूनां जायते त्रागमत्स्यतः स्वामिनारायणाय स्वाहा स्वाहा स्वधामृतभुजो देवाः सन्त्यार्जवप्रियाः क्रव्यादा राक्षसा एव ततो मांसं विवर्जयेत् स्वामिनारायणाय स्वाहा अनुद्वेजयतो द्विजान् न भयं क्वापि विद्यते भूतद्रोग्धुस्त्विहामुत्र भयं नैव निवर्तते स्वामिनारायणाय स्वाहा यद्यत्र खादको न स्यान्न तदा घातको भवेत् न क्रेता नापि विक्रेता मांसस्यातो न भक्षयेत् स्वामिनारायणाय स्वाहा धनेन क्रयिको हन्ति खादकश्चोपभोगतः घातको वधबन्धाभ्यां मार्कण्डेयो ब्रवीदिति स्वामिनारायणाय स्वाहा आहर्ता चानुमन्ता च विशस्ता क्रयविक्रयी संस्कर्ता चोपभोक्ता च खादकः सर्व एव हि स्वामिनारायणाय स्वाहा देहपुष्टिं विना कोऽपि गुणो नास्त्यामि शासने देहस्तु दुःखरोपोऽस्ति कृतघ्नः क्षणभङ्गुरः स्वामिनारायणाय स्वाहा दोषास्तु बहवः सन्ति नृणामामिषभक्षणे हिंसमाश्रित्य वर्तन्ते यतः पापानि सर्वशः स्वामिनारायणाय स्वाहा नानाजन्मजरा रोगात् मृत्युदुःखैर्निपीडितः संसारे परिवर्तन्ते ये जना जीवहिंसकाः स्वामिनारायणाय स्वाहा कुम्भीपाकेषु पच्यन्ते ते चैवानेकयोनिगाः नराधिकदुःखे च गर्भवासेऽपि चावशाः स्वामिनारायणाय स्वाहा सूक्ष्मकीटवधेऽप्यस्ति दोष एव महानृणां सन्ति प्राणा प्रियतमः सर्वेषामपि देहिनां स्वामिनारायणाय स्वाहा आगच्छच्छकटाराव भीतो धावन् जिजीविषुः प्राणः प्रेष्ठ ममेत्याह व्यासं कीटो यतः पुरा स्वामिनारायणाय स्वाहा अभयं सर्वभूतेभ्यो यो ददाति दयापरः स एव निर्भयो लोके इहामुत्राप्य संशयं स्वामिनारायणाय स्वाहा नैनं व्यालमृगाघ्नन्ति न पिशाचा न राक्षसाः मुच्यते भयकाले स मोक्षयेद्यो भयात् परान् स्वामिनारायणाय स्वाहा
मृत्युकाले महान् कम्पः पशूनामपि जायते तस्मान्नरो दया कुर्यात् यथात्मनि तथा परे स्वामिनारायणाय स्वाहा मांसभक्षयिता मूत्र यस्य मांसमिहात्म्यहम् एतन्मांसस्य मांसत्वं प्रवदन्ति मनीषिणः स्वामिनारायणाय स्वाहा यज्ञार्थं पशवः सृष्टा इत्येव श्रुतिशासनात् यज्ञादन्यत्र यज्ञन्तिं पशुंस्ते राक्षसः किल स्वामिनारायणाय स्वाहा यज्ञेषु पश्वालम्भोऽपि न साक्षाद्वेदसम्मतः किन्तु सात्विकवृत्तीनां रागद्हिंसा निवृत्तये स्वामिनारायणाय स्वाहा आदौ कृतयुगे धर्मः सत्यदान तपोजपः आसीत् सत्त्वगुणोद्रेके सर्वेषां च हितावहः स्वामिनारायणाय स्वाहा प्रवृत्तस्य ततो यज्ञो यत्र व्रीहिमयः पशुः तेन यजन्त यज्वानः पुण्यलोकाभिकाङ्क्षिणः स्वामिनारायणाय स्वाहा तमोनुविद्धे रजसि काले नाथ समुत्सृते बुद्धिभेदो भवनॄणां देवानां चाधिकारिणां स्वामिनारायणाय स्वाहा हिंसालिङ्गस्ततो मन्त्रान् इन्द्रो विश्वजिदाह्वयः स्वायम्भुवेन्तरे पूर्वं त्रेतायां समवर्तयत् स्वामिनारायणाय स्वाहा आदौ यज्ञोऽपि तेनेव वाजिमेधाभिदो महान् साक्षात् पश्चालमं भयूतः स्वयं कृत्वा प्रवर्तितः स्वामिनारायणाय स्वाहा कथयामि कथामेतां यज्ञसम्बन्धिनीं च ते प्रोक्ता वायुपुराणे या मात्स्यस्कान्दे च भारते स्वामिनारायणाय स्वाहा पुरा बभूव देवेन्द्र आद्ये स्वायम्भुवान्तरे नाम्ना विश्वजिदित्युक्तो मन्त्रविद्या विशारदः स्वामिनारायणाय स्वाहा त्रेतामुखे स्वश्वमेधं यज्ञं प्रावर्तयत् प्रभुः स्वनियम्यर्देवगणैः सह सम्भृतसाधनः स्वामिनारायणाय स्वाहा इन्द्रियाणाम् अधिष्ठान्त्रिन् देवा देवांस्त इजीरे तत्राश्वमेधे वीतते समाजग्मुर्महर्षयः स्वामिनारायणाय स्वाहा निषेधुस्ते सभा मध्ये तत्र देवैः समर्चिताः ददृशुर्यज्ञसंभारान् ऋषीन् देवान् समुत्सुकान् स्वामिनारायणाय स्वाहा तत्राथ ददृशुर्बद्धान् दीना सङ्गक्रोशतः पशून् ततो विश्वजितं प्रोचुः सर्वेषां शृण्वतां च ते स्वामिनारायणाय स्वाहा अधर्मो धर्मघाताय प्रारब्धः पशुभिस्त्वया नायं धर्मो ह्यधर्मोऽयं न हिंसा धर्म उच्यते स्वामिनारायणाय स्वाहा आगमेन भवान् सर्वं प्रकरोतु यदिच्छति विधिदृष्टेन यज्ञेन धर्मेणावध्यसेतुना स्वामिनारायणाय स्वाहा एवमुक्तः सुरेन्द्रैस्तैर्ऋषिभिस्तत्त्वदर्शिभिः नागृह्णद्वचनं तेषां मानमोहसमन्वितः स्वामिनारायणाय स्वाहा ते तु खिन्ना विवादेन तत्व्यक्युक्ता महर्षयः सन्धाय वाक्यमिन्द्रेण प्रपच्छुः खचरं वसुं स्वामिनारायणाय स्वाहा महाप्राज्ञ कथं दृष्टस्त्वया यज्ञविधिर्नृप इति पृष्टो जगादैवं सोविचार्य बलाबलं स्वामिनारायणाय स्वाहा यष्टव्यं पशुभिर्मेध्ये रसोषधिफलैरपि हिंसा प्रधानो वे यज्ञ विधिद्रष्टो हि वैदिकः स्वामिनारायणाय स्वाहा इत्युक्तमात्रे स वसुः पपात धरणीतले ऊर्ध्वचार्यपि भूचारी स एवं वचसा भवत् स्वामिनारायणाय स्वाहा धर्माणां संशयश्चेता राजा वसुरधो गतः हिंसायाः कथनाद्यज्ञे देवानां पक्षपाततः स्वामिनारायणाय स्वाहा ज्ञातुं शक्यो न वेदार्थो बुद्धिमद्भिरपि ध्रुवं तस्मादनिश्चयाद् वक्तुं धर्मशक्यो न केनचित् स्वामिनारायणाय स्वाहा अधिकारानुसारेण वेदो धर्मान् ब्रवीति यत् बहुद्वारस्य धर्मस्य सूक्ष्मा दूरनुगागतिः स्वामिनारायणाय स्वाहा एवं विवादः सुमहान् आसीत् यज्ञप्रवर्तने ऋषीणां देवतानां च पूर्वं स्वायम्भुवान्तरे स्वामिनारायणाय स्वाहा ततस्ते ऋषयो दृष्ट्वा यतं धर्मं बलेन तु अवश्यं भाविनं दृष्ट्वा जग्मुः सर्वे यथागतं स्वामिनारायणाय स्वाहा गतेषु मुनिसङ्घेषु देवयज्ञमकुर्वत एवं रजस्तमो वृद्ध्या हिंसायज्ञ प्रवर्तते स्वामिनारायणाय स्वाहा यादृशं च युगं यत्र द्विजा यागृगुणास्तथा तादृशं हि तदा शास्त्रं प्राधान्येन प्रवर्तते स्वामिनारायणाय स्वाहा तस्मान्न हिंसा कार्येते यदुक्तं ऋषिभिर्वचः प्रमाणवाक्यं तद्ध्येव गृहीतव्यं मुमुक्षुभिः स्वामिनारायणाय स्वाहा अद्रोहश्चाप्यलोभश्च दमो भूतदयाशमः ब्रह्मचर्यं तपः सत्यम् अनुक्रोश क्षमा धृतिः स्वामिनारायणाय स्वाहा सनातनस्य धर्मस्य मूलमेतदिरीतितं तस्मात् त्याज्यं सदा मांसम् इत्येषा परमा स्थितिः स्वामिनारायणाय स्वाहा अहिंसादिः परो धर्मः प्राचीनो नाधुनातनः असन्मतं ततस्त्वक्त्या श्रीकृष्णाश्रयमाचर स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इत्याश्रुत्य हरेर्वाचं कीचकोऽतीव विस्मितः सर्वज्ञं तं प्रभुं मेन हृदि चासन्निजं मतं स्वामिनारायणाय स्वाहा मकार्येर्जनं देव्या अप्राणं तदा सतु
प्रतिपादयितुं नेव शशाक पुरतो हरेः स्वामिनारायणाय स्वाहा। निर्मानो निर्मदो भूत्वा भीतश्चाधर्मतो वृषं किञ्चित् स्वमान रक्षार्थं तं प्रणम्याब्रवीद्वचः स्वामिनारायणाय स्वाहा। नारायण मुने सत्यं त्वया प्रयोच्यते वचः प्रातरानीय मद्ग्रन्थान् दर्शयिष्ये पुरातनात् स्वामिनारायणाय स्वाहा। किञ्चित् कार्यं साम्प्रतं मे भवतीति व्रजाम्यहम् इत्युक्त्वा स ययौ शीघ्रं सह शिष्यादिभिस्ततः स्वामिनारायणाय स्वाहा। प्रावृत्य वासवा वक्त्रं म्लाम्नं भीतं स वै पथुः सोगाद्गेहं यथा सर्पो वेनतेयन्मुखच्युत स्वामिनारायणाय स्वाहा। गथेत तस्मिन् भगवान् स्वाशिते सह तत्क्षणं सस्नौ तडागे वितते तत्संसर्गागनुत्तये स्वामिनारायणाय स्वाहा। पुनः सभां समभ्येत्य प्रभुः प्राह निजाश्रितान् देव्याः पूजा मया नेव भक्ता वाद्यत्र खण्डिता स्वामिनारायणाय स्वाहा। किन्त्वधर्मो हि तत्रस्थो मया सम्यक् निषूदितः नैवावज्ञः ततः कार्या देव्या धर्मावनस्थितेः स्वामिनारायणाय स्वाहा। सभायां विदुषो विप्रान् सद्वाक्यैरितिरञ्जयन् धर्मस्यैवावनं चक्रे ह्रियमाणस्य दुर्जनैः स्वामिनारायणाय स्वाहा। प्रमाणवाक्यैः प्रबलैः शाक्तमार्गस्थितं महत् मकारपञ्चकाख्यं स पापमेवामनिन्यषत् स्वामिनारायणाय स्वाहा। गन्धपुष्पधृतक्षीरैर्देव्याः सम्यक् पूजनम् बलिं च माशवटकैः स्थापयामास स प्रभुः स्वामिनारायणाय स्वाहा। एवं सद्धर्ममर्यादां तस्य स्थापयतो हरेः मोक्षदैकादशी तत्र प्रत्यपद्यत भूमिप स्वामिनारायणाय स्वाहा। कारयामास तस्यां च कृष्णार्चन महोत्सवं ग्रामान्तरेभ्य आजग्मुर्जनास्तत्र सहस्रशः स्वामिनारायणाय स्वाहा। दर्भावत्यागता भक्तः स्वपुरागमनायतं प्रार्थयन्नुत्सवस्यान्ते विष्णुगुप्तादयो मुहुः स्वामिनारायणाय स्वाहा। तेभ्यः प्रसन्नो भगवांस्तदेव सहतैस्ततः निर्ययो तत्पुरं गन्तुरारूढो जविनं हयं स्वामिनारायणाय स्वाहा। जयतल्पपुरस्थभक्तवृन्दं सनिवर्त्यानुगतं वृतोष्ववारैः पथि चावसथेषु भक्तिभाजां निवसन् सर्षिगणः पुरं तदायत् स्वामिनारायणाय स्वाहा। इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे जयतल्पपुरे क्षुद्रक्षाक्तमतखण्डने अहिंसा धर्मस्थापन वादिपराजय निरूपण नाम 47 स्वामिनारायणाय स्वाहा। अथ द्वितीये प्रकरणे 48 सुव्रत उवाच स्वामिनारायणाय स्वाहा। प्रत्युज्ययुस्तमायान्तं ज्ञात्वा पौरजना नृप गीतवादित्रघोषैश्च नादयन्तोद्दशो दश स्वामिनारायणाय स्वाहा। अश्ववारैः परिवृतं चञ्चत्कुन्तकरैरथ आयान्तं तं हरिं दूरात् दृष्ट्वा धावन् सहस्रशः स्वामिनारायणाय स्वाहा। ततस्तं प्राप्य झटिति प्रणे मुदर्दण्डवज्जनः आनन्दाश्रुणमुञ्जितो ह्यष्टः पुलकितत्वचः स्वामिनारायणाय स्वाहा। भगवान् अपि तान् भक्तान् मानयित्वा यथोचितं तैः स्तूयमान सत्कीर्तिः पुरमभ्ययौ ततः स्वामिनारायणाय स्वाहा। स्वदर्शनार्थं जनता सम्मर्दः स्यान्महानिति पुरात् बहिर्वटाद्धस्तात् स्वावास समकारयत् स्वामिनारायणाय स्वाहा। ततो मुनीन् पार्षदांश्च नानादेशगतान् जनान् योषितश्च यथा योग्यं भगवान् समवासयत् स्वामिनारायणाय स्वाहा। निजानन्दयन् भक्तान् धर्ममार्गं प्रवर्तयन् उवास तत्र स हरिः पुपूजुस्तं च ते जनाः स्वामिनारायणाय स्वाहा। केसरा गुरुकस्तूरी मिश्रैः कुङ्कुमचन्दनैः सुगन्धिभिः पुष्पहारैः सद्वस्त्रैश्च विभूषणैः स्वामिनारायणाय स्वाहा। उपहारान् बहुविधान् निवेद्य पुरवासिनः चक्रु निराजनं भक्त्या कुर्वन्तो गुणकीर्तनं स्वामिनारायणाय स्वाहा। आतिथ्यं सुमुनेस्तस्य चक्रुः पौरा यथोचितं पुमांसश्च स्त्रियो भक्ताः परिचर्यामकुर्वत स्वामिनारायणाय स्वाहा। पौराणिको मया रामो गोविन्दश्च कुबेरजित् निर्भयो भ्रातृरामश्च हरिकृष्णादयो द्विजः स्वामिनारायणाय स्वाहा। रघुनाथदासयुग्मं विष्णुगुप्तश्च राजजित् प्रयागदास प्रमुखा विशः पर्यचनश्च
शतं स्वामिनारायणाय स्वाहा अबला शर्करा दत्ता शिवाद्या योषितस्तथा परिचर्यारता आसन् दृढभक्त्य आदरात् स्वामिनारायणाय स्वाहा अथ तत्रागतेर्विप्रेर्विद्वद्भिः सहस्रशः भगवान् कारयामास विष्णुयागमहोत्सवं स्वामिनारायणाय स्वाहा कुण्डं च मण्डपं विप्रास्तत्र कृत्वा यथाविधि दशांश होमं कृत्वा च चक्रुः पूर्णाहुतिं ततः स्वामिनारायणाय स्वाहा महद्भिरेव सम्भारेर्यज्ञ आसीत् स उत्तमः यत्र हव्येस्तुराः सर्वे तुतुषुः पायसादिभिः स्वामिनारायणाय स्वाहा प्रचुराज्यसितेर्भोज्यैर्दक्षिणाभिश्च वाडवः यत्र सन्तुतुषुः सर्वे ये चान्ये अन्नार्थिनोऽपि ते स्वामिनारायणाय स्वाहा पक्वान्नानां लड्डुकानां सितानां घनसर्पिषा बभूवुराशयो यत्र गण्डशैलनिभा नृप स्वामिनारायणाय स्वाहा दीयतामेतद् भुज्यतामिति आसीत् सूतुमुलो घोषो विप्राणां यत्र सर्वतः स्वामिनारायणाय स्वाहा तेभ्यश्च दक्षिणाः प्रादाद्विद्वद्भ्यस्तु विशेषतः पात्रापात्रविचारज्ञो भगवान् स यथोचितं स्वामिनारायणाय स्वाहा कन्यादानान्यनेकानि कारयामास च प्रभुः तथा द्विजकुमाराणां मोञ्जिबन्धान् यथाविधि स्वामिनारायणाय स्वाहा रङ्केभ्यः पापभीरुभ्यो दुर्बलेभ्यश्च भूरिशः धनं सदापयामास दरिद्रेभ्यश्च सर्ववित् स्वामिनारायणाय स्वाहा याचकेभ्यो ह्यलङ्कारान् स्वर्णशृङ्खलकादिकान् ददो च सहसा प्रीतो वस्त्राणि विविधानि च स्वामिनारायणाय स्वाहा भूमिदानं च गोदानम् अश्वदानं तथैव च महादानानि सर्वाणि कारयामास सोच्युतः स्वामिनारायणाय स्वाहा यथा यज्ञो महानासीत् दर्भवत्यां हरेस्तथा न भूमौ भूपतेः कोऽपि दृश्यते श्रूयतेऽपि वा स्वामिनारायणाय स्वाहा संवत्सरे विक्रमाख्ये वर्तमाने महामखम् एतं समापयत् पौष्यां भुवि विस्मापयन् नृपान् स्वामिनारायणाय स्वाहा अत्रेव साक्षात् भगवत् समीक्षां गुरुः शतानन्दमुनिर्मतां पत संस्थापयामास निजान्तिकेतं प्रीत्या हरिश्च क्षितिपस्वभक्तान् स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे दर्भावतीपुरे विष्णुयागमहोत्सवनिरूपणनाम 48 स्वामिनारायणाय स्वाहा वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय ओम नमः श्री वासुदेवाय नमः ओम श्री स्वामिनारायणाय नमः ओम श्री नरनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रभवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिधर्मात्मजाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अजन्मने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री हरि कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री घनश्यामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धार्मिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिनंदनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री प्रियतोदराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री शुद्धाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री राधा कृष्ण इष्ट देवताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मरुत्सुतप्रियाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा काल भैरवाद्यति भीषणाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा देवेन्द्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री चिताहाराय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा तीव्रवैराग्याय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आस्तिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योगेश्वराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योगकला प्रवृत्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धैर्यवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ज्ञानिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री परमहंसाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीर्थकृते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीर्थिकाच्युताय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा क्षमानिधे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दोनिद्राय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ध्यानिष्ठाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा तपप्रियाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सिद्धेश्वराय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा मंत्राय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ब्रह्म विद्या प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पाषण्डोच्छेदन पटवे नमः
ओम श्री स्वामिनारायणाय स्वाहा स्वस्वरूपाचल स्थिते नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रशांत मूर्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दोषाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सुरगुरुवादिमोहनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कारुण्यनेनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उद्वार्थ प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री महाव्रताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री साधुशीलाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साधु विप्र प्रपूजकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साकार ब्रह्म वर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामी नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री काल दोष निवारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्शास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय स्वाहा सद्यः समाधि स्थितिकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कौलद्विषे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कलितारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दम्भाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वाग्मिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्मत्सराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अतिपावनाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा भद्रते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अपराजिताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आसमुद्रांत सत्कीर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उदाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सहजानंदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साध्वी धर्म प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कंदर्प दर्प दलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वैष्णव कृतकारकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पंचायतन सन्मानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रगल्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निस्पृहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अरोषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा षडूर्मि विजयक्षमाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा निरंकृते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अद्रोहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री रुजवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नियामकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उपशमस्थितये नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा विनयवते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गुरुवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री जातवैरिणे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा निर्लोभाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा महापुरुषाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा आत्मदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा अखंडितार्षमर्यादाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा यमदूत विमोचकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पूर्णकामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्यवादिने नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा गुणग्राहिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गतस्मयाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सदाचार प्रियधराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय ओम स्वाहा श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता। प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी
ચરણે શીશ ધરાથી ચરણે શીશ ધરાથી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વારી પ્રભુ દ્વિજ કુળ તનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતાય અવિનાશી પ્રભુ કરતાય અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણા નિધિ કરુણા બહુ કીધી વાલે આનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સીધી प्रभु जय सदगुरु स्वामी। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।